नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्काय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो अन्ध्रे च हनीयसे च नमो वृक्षेभ्यो हरिवेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीक्षाय च कूर्याय च नमः पार्याय च भार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आधार्याय च लाज्याय च नमः शिष्प्याय च भेण्याय च नमः शिखज्याय च प्रवाह्याय च नमः हिरण्याय च प्रबध्याय च नमः कृगंशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गुह्याय च नमः स्तल्प्याय च गेह्याय च नमः कार्याय च गह्वरेष्ठाय च नमो आर्तलय्याय च निवेश्याय च नमः पागुंधव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय च लभ्याय च नमः ऊर्व्याय च शून्याय च नमः पन्याय च वन्नसज्जाय च नमो मकरमाणाय चाभिघ्नते च नमः आक्षितते च प्रक्षितते च नमो वह्किरेभ्यो देवानागुंहृदयेभ्यो नमो विक्षीणकेभ्यो नमो विजन्भत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीभत्केभ्यः द्रापे अन्धसस्पते दरिद्रन्नीललोहिता येषाम् वरुषाणामेषाम् पशूनाम् माहेर्मा रोमो येषाम् किञ्चनाममत याते रुद्रशिवा तनोः शिवाभिस्वाह भेषजी शिवा रुद्रस्य भेषजी तया नामृणजीवसे इमागुम् रुद्राय तपसे कभद्दिने क्षयद्वीराय प्रभामहे मतिम् यथा नः शमसद्विपदे चतुष्पदे विश्वम् पुष्टम् ग्रामे अस्मिन्ननातुरम् मृणानो रुद्रोतनामयस्कृधि क्षयद्वीराय नमः